श्रीगुरुभ्यो नमः। हरिः ॐ। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। अथ सङ्गच्छध्वम् इत्यादिमन्त्राणाम् आङ्गिरस संवनन ऋषिः, संज्ञानं देवता, अनुष्टुभादिछन्दः, श्रीरामकृष्णप्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। ॐ सङ्गच्छध्वं संवदध्वं सं वो मनांसि जानतां, देवा भागं यथा पूर्वे सञ्जानाना उपासते। समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम्, समानं मन्त्रमभिमन्त्रयेव, समानेन वो हविषा जुहोमि, समानैव आकूतिः समाना हृदयानि वः, समानमस्तु वो मनो यथा वः सुसहासते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः।